महोदय। महोदय प्रारंभं करोतु। आरंभ करोतु। आं महोदय। जी। ध्येय मंत्र। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय निजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन, संस्कृतस्य कृते यजन, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। बहु सम्यक् महोदय। चेतन महोदय, द्वितीय दिवसस्य कक्षा कृपया प्रारम्भं करोतु। किन्तु अग्रे पुनरावर्तनं कारयतु। सर्वेषां स्वागतम्। सर्वेषां धन्यवादः यत् भवन्तः अद्य समयं निष्कास्य अत्र आगतवन्तः। अस्तु, तर्हि वयम् अद्यतनी अहम् इतः पश्यामि यत् बहवः जनाः परिवारेण सह उपविष्टाः सन्ति। परिवारेण सह मम परिवारेण सह सौभाग्यं उपविशन्ति। यत् इदानीं संस्कृतभाषा मातृभाषा भविष्यति, पारिवारिक भाषा भविष्यति, संस्कृतगृहं भविष्यति। शोभनम्। अस्तु, तर्हि अहम् अधिकं समयं न स्वीकृत्य कक्षायाः आरम्भं करोमि। ह्यः वयं पठितवन्तः संस्कृतभाषायां कति लिङ्गाः भवन्ति। कति लिङ्गाः भवन्ति संस्कृतभाषायां? त्रयः त्रयः भवन्ति। लिङ्गाः। स्त्रीलिङ्ग, पुल्लिङ्ग, नपुंसकलिंग। नपुंसकलिंग। तीसरा लिंग कौन सा है? तृतीय लिंग कहा? नपुंसकलिंग। नपुंसकलिंग। शोभनम्। स्त्रीलिंग, पुल्लिंग, नपुंसकलिंग। शोभनम्। अस्तु, तर्हि वयम् आरम्भं कृतवन्तः ह्यः परिचयात्। मम नाम चेतनः। मम नाम चेतनः। मम नाम चेतनः। राहुल महोदय, भवतः नाम किम्? महोदय, मम नाम राहुलः अस्ति। भवान् भवान् नाम किम्? भवान्। भवान् भवान्। नाम किम्? भवान्। भवान्। मम नाम चेतनः। भवतः नाम किम्? मम नाम राहुलः अस्ति। हाँ, मम नाम राहुलः अस्ति। भवतः नाम किम्? भवतः नाम किम्? इदानीं भवान् किम्? इदानीं भवान् थैंक यू। शृण्वन्तु। भवतः नाम किम्? मम नाम मम नाम चेतनः। मम नाम चेतनः। चेतना। मम नाम चेतनः। मम नाम चेतनः। अजय महोदय, भवतः नाम किम्? अरे एक निमिष, भवतः नाम किम्? मम मम नाम मम नाम अजय कुमार। अजय कुमार। भवतः नाम किम्? मम नाम चेतनः। पश्यन्तु, एका सूचना अस्ति। यदि भवन्तः इच्छन्ति यत् अहं प्रश्नं करोमि तर्हि कृपया स्ववीडियो उद्घाटयन्तु। यदा पर्यन्तं भवन्तः वीडियो न उद्घाटयन्ति अहं वार्तालापं न करिष्यामि भवद्भिः सह। अस्तु, यदि भवन्तः इच्छन्ति यत् अहं भवद्भिः सह वार्तालापं करोमि, अहं प्रश्नं पृच्छामि, तर्हि भवतां वीडियो उद्घाटितं भवेत्। अस्तु, यदा पर्यन्तम् अहं निश्चितं न भविष्यामि यत् भवन्तः अस्ति वा नास्ति। केचन जनाः किं कुर्वन्ति, कक्षायां सन्ति जूम् मध्ये किन्तु शयनं कुर्वन्ति। अहं वदामि महोदय महोदय, सः तु शयनं करोति। सः जूम् मध्ये अस्ति किन्तु ऑडियो वीडियो पिधानं कृत्वा सः शयनं करोति।
सः स्वप्नं पश्यति। न जानामि स्वप्ने सः किं पश्यति। अस्तु तर्हि मम नाम भवतः नाम मम नाम चेतनः वेदांत भवतः नाम किं वेदांत नागोथानेकर भवतः नाम किं मम नाम वेदान्तः भवतः नाम किम्? मम नाम मम नाम चेतनः। अस्तु मम नाम चेतनः मम नाम चेतन अरविंद महोदय भवतः नाम किं भवतः नाम किं अनम्यूट। मम नाम अरविन्दः। मम शोभनं नाम मम नाम अरविन्दः। अरविन्दः मम नाम चेतनः महेन्द्र महोदय भवतः नाम किं मम नाम महेन्द्र भवतः नाम किम्? आ, मम नाम किं मम नाम चेतनः अहं वारं वारं मम नाम विस्मरामि मम नाम चेतनः अस्तु मम नाम चेतनः अथर्व सिंह राजपूत भवतः नाम किं नाम अथर्वः भवतः नाम मम नाम चेतनः शोभनं मम नाम भवतः नाम कस्य कृते अस्ति भवतः नाम अस्ति पुल्लिङ्गस्य कृते इदानीं वयं वार्तां कुर्मः स्त्रीलिङ्गस्य कृते मम नाम चेतनः मम नाम चेतनः विभा भगिनी भवत्याः नाम किं भवत्याः नाम किं मम नाम विवाह भवत्य विभानि भवत् केवलं विभा विभानि केवलं विभा मम हाँ नाम अच्छा। विभा केवलं विभा मम नाम विभा भवत नाम नामानि किम्? नाम नाम मम मम नाम विभा नामः मम नाम नामानि नाम नामः मम नाम विभा मम नाम विभा शोभनं भवत नाम किम्? मम नाम चेतनः अस्तु मम अस्तु। नाम चेतनः प्रगति चावड़ा भवत्याः नाम किम् मम नाम प्रगतिः। मम नाम प्रगति मम नाम प्रगति अस्तु मम नाम चेतनः ज्योति भगिनी भवत्याः नाम किम् मम नाम ज्योति भवतः नाम किम्? मम नाम चेतनः अस्तु मम नाम भवतः नाम भवत्याः नाम पुल्लिङ्गस्य कृते भवतः स्त्रीलिङ्गस्य कृते भवत्याः मम नाम चेतनः घटा भगिनी भवत्याः नाम किम् मम नाम घटा मम नाम घटा शोभनं भवत्याः मम नाम नाम किम्? भवतः नाम भवत्याः नाम भवतः अस्तु नाम कृपया किम्? ध्यानं ददातु मम अस्ति मम नास्ति है ना मम नाम मम नाम ठीक है अस्तु तर्हि इदानीम् इदानीं वयम् अग्रे चलामः अस्तु पश्यन्तु संस्कृतं संस्कृतं सः देवः सः कः सः देवः सः कः सः देवः सः महापुरुषः पश्यन्तु एकं चित्रं पश्यन्तु किमस्ति एषः शिक्षकः एतत् चित्रम् एषः शिक्षकः शिक्षकः चित्रं शिक्षकः दूरम् अस्ति चित्रं दूरम् अस्ति अस्तु दूरम् अस्ति शिक्षकः चित्रं परस्परं दूरम् अस्ति अतः शिक्षकः वदति सः विवेकानन्दः कः विवेक सः महापुरुषः कः महापुरुषः सः महापुरुषः पश्यन्तु चित्रं दूरम् अस्ति है ना शिक्षकः दूरम् अस्ति अतः सः किं वदति सः महापुरुषः कः महापुरुषः सः महापुरुषः पश्यन्तु
सः चन्द्रशेखरः, सः देशभक्तः, सः देशभक्तः, देशभक्तः दूरम् अस्ति, देशभक्तः दूरम् अस्ति, सः देशभक्तः, सः कः, सः देशभक्तः, एषः पुरुषोत्तमः, एषः पुरुषोत्तमः, कः पुरुषोत्तमः, एषः पुरुषोत्तमः, अस्तु, एषः देशभक्तः, एषः देशभक्तः, कः देशभक्तः, एषः देशभक्तः, एषः वैज्ञानिकः, एषः कः, एषः वैज्ञानिकः, कः वैज्ञानिकः, एषः वैज्ञानिकः, अस्तु, सः देशभक्तः, एषः महापुरुषः, पश्यन्तु, सः देशभक्तः, सः देशभक्तः, कर्सर घूम गया, हाँ, सः देशभक्तः, एषः महापुरुषः, सः देशभक्तः, एषः महापुरुषः, सः देवः, एषः पुरुषोत्तमः, सः देवः, एषः पुरुषोत्तमः, अस्तु, सः महापुरुषः, एषः वैज्ञानिकः, सः महापुरुषः, एषः वैज्ञानिकः, पश्यन्तु, वैज्ञानिकः समीपम् अस्ति, महापुरुषः दूरम् अस्ति, यदि दूरम् अस्ति तर्हि सः, यदि समीपम् अस्ति तर्हि एषः, सः एषः कः, अस्तु, सः देशभक्तः, एषः राजनेता, सः देशभक्तः, एषः राजनेता, सः एषः कः, सः गायकः, कः गायकः, सः गायकः, एषः लेखकः, कः लेखकः, एषः लेखकः, सः कः, सः शिक्षकः, एषः कः, एषः देशभक्तः, अस्तु, सः एषः कः, सा देवी, का देवी, सा देवी, सा वीरांगना, का वीरांगना, सा वीरांगना, एषा वैज्ञानिका, का वैज्ञानिका, एषा वैज्ञानिका, सा वैज्ञानिका, सा बोला ना मैंने, कैसा बोला, सा बोला ना, सा वैज्ञानिका, एषा तपस्विनी, का तपस्विनी, एषा तपस्विनी, का तपस्विनी, एषा तपस्विनी, एषा, पश्यन्तु, एषा देवी, एषा देवी, पश्यन्तु, यदि समीपम् अस्ति तर्हि एषा, यदि दूरम् अस्ति तर्हि सा, अस्तु, का देवी, एषा देवी, एषा माता, का माता, एषा माता, दिशा रे कुमार भगिनी और संगीता राय भगिनी, यदि भवतां किमपि प्रश्नः, कोऽपि प्रश्नः अस्ति तर्हि कृपया चेट् मध्ये लिखन्तु, अहम् इदानीं वार्तालापं कर्तुं न शक्नोमि, समयः बहु न्यूनः अस्ति अस्माकं समीपे, केवलं 10 वादनपर्यन्तम् एव अस्माकं कक्षा अस्ति, पाठ्यक्रमः बहु अधिकः अस्ति, है न, क्षम्यतां कृपया, अस्तु, पश्यन्तु, सा देवी, एषा तपस्विनी, सा देवी, एषा तपस्विनी, सा वीरांगना, एषा देवी, सा का, सा वीरांगना, एषा देवी, पश्यन्तु, सा वैज्ञानिका, एषा माता, सा वैज्ञानिका, एषा माता, पश्यन्तु, दूरम् अस्ति तर्हि सा, समीपम् अस्ति तर्हि एषा, दूरम् अस्ति तर्हि सा, समीपम् अस्ति तर्हि एषा, सा एषा का, सा एषा का, ठीक है, सा गायिका, एषा लेखिका, का लेखिका, एषा लेखिका, सा का, सा शिक्षिका, एषा का, एषा सेविका, सा एषा का, स्पष्टं, सा एषा का, एषा, इदानीं वयं चर्चयामः नपुंसकलिङ्गस्य कृते, तत् फलं, किं फलं, तत् फलं, किं फलं, तत् फलं, पश्यन्तु, फलं दूरम् अस्ति, किम् अस्ति, अत्र दूरी अस्ति न, शिक्षकः फलं, शिक्षकः फलं मध्ये स्थानम् अस्ति, दूरम् अस्ति न, अस्तु, तत् पुष्पं,
किम पुष्पम? तत् पुष्पम। तत् पुष्पम। तत् वाहनम। किम वाहनम? तत् वाहनम। एतत् पुस्तकम। किम पुस्तकम? एतत् पुस्तकम। एतत् गृहम। किम गृहम? एतत् गृहम। किम गृहम? एतत् गृहम। एतद् व्यजनम। किम व्यजनम? एतद् व्यजनम। एतद् व्यजनम। तत् फलकम। किम फलकम? तत् फलकम। एतत् पुस्तकम। तत् फलकम। एतत् पुस्तकम। तत् एतत्। दूरम अस्ति तर्हि तत्, समीपम अस्ति तर्हि एतत्। एक बार हम गच्छामि चेट् मध्ये। अस्तु, किमपि कोऽपि प्रश्नः नास्ति। अस्तु अस्तु, सः एषः कः इति न? अस्तु, तत् एतत् किं न? सः महापुरुषः। अग्रे चलामः। पश्यन्तु, सः एषः कः, सा एषा का, तत् एतत् किं? पुल्लिङ्गस्य कृते सः एषः कः, स्त्रीलिङ्गस्य कृते सा एषा का, नपुंसकलिङ्गस्य कृते तत् एतत् किं? सः एषः कः, सा एषा का, तत् एतत् किं? स्पष्टम्? यदि दूरम् अस्ति तर्हि सः सा तत्। यदि समीपम् अस्ति तर्हि एषः एषा एतत्। यदि प्रश्नः अस्ति तर्हि कः का किम्? अस्तु, एतत् केवलं पुनरावृत्तिः अस्ति। अस्तु, अग्रे चलामः। पश्यन्तु, अहं छात्रः, भवान् कः? अहं छात्रः। भवान् कः? अहं युवकः। भवान् कः? अहं गायकः। अहं लेखकः। अहं वैज्ञानिकः। अहं भवान्। अहं शिक्षिका। अहं भवती का? अहं छात्रा। अहं लेखिका। अहं सेविका। न, एक निमिष, अहं प्रश्नं पृच्छामि। अहं शिक्षकः। देवमहोदय, अहं देवमहोदय, देवमहोदय कुत्र भवान् कुत्र पश्यति? अत्र पश्यतु। देवमहोदय, भवान्, अहं शिक्षकः, भवान् कः? देवमहोदय, अहं शिक्षकः, भवान् कः? देवमहोदय कुत्र गतवान्? इदानीं तु अत्र आसीत्। अस्तु, अहं शिक्षकः। हसन महोदय, हसन महोदय, भवान् कः? अहं शिक्षकः, भवान् कः? अहं छात्रः, भवान् कः? अहम् अहम् अस्तु, भवतां समीपे दो निमिषे है ना? कृपया भवन्तः सर्वे स्वपरिचयं लिखतु। अहं शिक्षकः, अहं लेखकः, अहं गायकः, अहं वादकः। चेट् मध्ये शीघ्रं लिखन्तु। अहं सर्वेषां वाक्यानि पठामि। अहं शिक्षकः, दिलीप कुमार मिश्रा। अजय महोदय, अहं पाठकः, भवान् कः? अस्तु, शीघ्रं शीघ्रं। अजय महोदय, हाँ, वेदांत, अहम तबला वादकः। शोभनम, कल्पना दुबे, अहम शिक्षिका। लक्ष्मी भगिनी, अहम शिक्षिका। अवंती भगिनी, अहम गृहिणी। वेदांत पाठक, अहम शिक्षिका। ज्योति भगिनी, अहम गृहिणी। अहम शिक्षिका, अहम गायिका। ओके ओके, अस्तु अस्तु अस्तु। सौंदर्य विशेषज्ञ नीलिमा अग्रवाल, अरे वाह, सौंदर्य विशेषज्ञ, ब्यूटी पार्लर वाली ना, समझ गया। गदा, घटा भगिनी, अहम शिक्षिका। उमा भगिनी, अहम अधिकारी, अरे वाह। अहम संस्कृतानुरागिणी, अरे वाह, शोभनम। दिशा भगिनी, अहम चिकित्सिका, शोभनम। अहम वानप्रस्थी, अस्तु। अहम गृहिणी, अहम छात्रा, अहम शिक्षिका, अहम गृहिणी, अस्तु। अहम चित्रकारिका, शोभनम।
मोहित दवे अहम छात्रः कुसुम गग्गर अहम गृहिणी शोभनम। श्रेया भगिनी अहम गायिका उत्तम। लोकेश कुमार जोशी अहम संगीतज्ञः शोभनम। अस्तु अहम समाजसेवकः अस्तु पर्याप्तम्। अहम भवान भवती अहम चित्रकारः भवती का सुरेखा भगिनी भवती का अहं शिक्षिका अहं अहम शिक्षिका शिक्षिका अस्तु। अहम भवान भवती अहम स्वस्य कृते भवान पुल्लिंगस्य कृते भवती स्त्रीलिंगस्य कृते। अहम स्वस्य कृते भवान पुल्लिंगस्य कृते भवती स्त्रीलिंगस्य कृते। अस्तु पर्याप्तम् अग्रे चलामः। एतत् सर्वं वयं ह्यः पठितवन्तः। अहं केवलं पुनः अभ्यासं करोमि कारयामि अस्तु। पश्यन्तु अहम भवान भवती अहम भवान भवती अस्तु। भवान कः अहम लेखकः भवती का अहम नायिका अस्तु। भवान भवती अस्तु अग्रे चलामः। शब्दपरिचयः पश्यन्तु येषां शब्दानाम् अन्ते विसर्गः भवति न ते शब्दाः पुल्लिंग शब्दाः भवन्ति। वेद्यः पुल्लिंग अस्ति वेद्या स्त्रीलिंग अस्ति। पश्यन्तु एतत् अस्माकं कक्षायाः प्रमुखः बिन्दुः अस्ति। वयं कथं ज्ञास्यामः यत् कोऽपि शब्दः किम् अस्ति पुल्लिंग अस्ति स्त्रीलिंग अस्ति वा नपुंसकलिंग अस्ति। अतः तत् ज्ञातुम् अस्माभिः शब्दपरिचयस्य ज्ञानं भवेत् न। वेद्यः वेद्यः किम् अस्ति स्त्रीलिंग अस्ति पुल्लिंग अस्ति वा नपुंसकलिंग अस्ति। वेद्यः वेद्यः किम् अस्ति स्त्रीलिंग अस्ति पुल्लिंग अस्ति वा नपुंसकलिंग अस्ति। पुल्लिंग वेद्यः पुल्लिंग अस्ति शोभनम् उत्तमं पुल्लिंग शोभनं सर्वे उत्तरं ददाति। अहं चेट् मध्ये पश्यामि सर्वेषाम् उत्तराणि। वेद्या स्त्रीलिंग आरक्षिका स्त्रीलिंग आरक्षकः पुल्लिंग अभिभाषकः पुल्लिंग अभिभाषिका स्त्रीलिंग प्राध्यापकः पुल्लिंग प्राध्यापिका स्त्रीलिंग अस्तु। छात्रा स्त्रीलिंग छात्रः पुल्लिंग गायकः गायकः पुल्लिंग गायिका स्त्रीलिंग अस्तु। नर्तकः पुल्लिंग नर्तकी स्त्रीलिंग अस्तु। पश्यन्तु आसन्दः पुल्लिंग चषकः पुल्लिंग दन्तकुर्चः पुल्लिंग दन्तफेनः पुल्लिंग स्यूतः पुल्लिंग स्थालिका स्थालिका किम् अस्ति स्त्रीलिंग अस्ति पुल्लिंग अस्ति वा नपुंसकलिंग अस्ति। स्थालिका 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 स्त्रीलिंग अस्ति। पश्यन्तु येषां शब्दानाम् अन्ते आ इत्यस्य मात्रा भवति ते शब्दाः स्त्रीलिंग शब्दाः भवन्ति। स्थालिका स्थालिका स्त्रीलिंग शब्दः अस्ति। वाह भवन्तः बहु उत्तमानि उत्तमानि उत्तराणि ददाति। अहं सर्वेषां वाक्यानि पठामि। लोकेश कुमार अंगद महोदय सर्वेषां चेट् मध्ये अहं पठामि। अहं चेट् मध्ये सक्रियः अस्मि। मौमिता पाल शोभनम् अंजु भगिनी शोभनम्। उत्पीठिका उत्पीठिका किम् अस्ति स्त्रीलिंग अस्ति पुल्लिंग अस्ति नपुंसकलिंग अस्ति। स्त्रीलिंग अस्ति शोभनम् अस्तु। छुरिका स्त्रीलिंग व्यजनं नपुंसकलिंग माला माला किम् अस्ति स्त्रीलिंग अस्ति पुल्लिंग अस्ति नपुंसकलिंग अस्ति। माला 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 स्त्रीलिंग अस्ति पुल्लिंग अस्ति नपुंसकलिंग अस्ति। माला स्त्रीलिंग अस्ति। दिशा भगिनी शोभनम् लोकेश कुमार महोदय शोभनम् उमा भगिनी प्रिया वंदना श्रिया अवंती भगिनी शोभनम् लक्ष्मी भगिनी सर्वे न लिखन्ति केचन एव लिखन्ति। अस्तु स्त्रीलिंग अस्ति। व्यजनं नपुंसकलिंग अस्ति अस्तु। गायकः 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 पुल्लिंग वृक्षः पुल्लिंग
चमसः पुल्लिङ्ग्, कण्डोलः पुल्लिङ्ग्, शुकः पुल्लिङ्ग्। अस्तु, अस्तु, उत्तमं। द्विचक्रिका, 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 शीघ्रं शीघ्रं, द्विचक्रिका स्त्रीलिङ्ग्, अजेन्द्र यादव, अरविंद पाठक महोदय, श्रवणं। कपाटिका स्त्रीलिङ्ग्, सिक्तवर्तिका, सिक्तवर्तिका अपि स्त्रीलिङ्ग्, शोभनम्। अग्निपेटिका स्त्रीलिङ्ग् अस्ति, शोभनम्। स्नेहा मालवीय, हाँ सोनी, आशा भगिनी, अंगद महोदय स्त्रीलिङ्ग् अस्ति। अग्निपेटिका अपि, हाँ उद्यानं नि वाटिका अस्ति न, वाटिका, वाटिका स्त्रीलिङ्ग् अस्ति, शोभनम्। लेखनी, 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 लेखनी किम् अस्ति, स्त्रीलिङ्ग् पुल्लिङ्ग् वा नपुंसकलिङ्ग्? लेखनी अस्ति स्त्रीलिङ्ग्, पश्यन्तु ई मात्रा अस्ति न, ईकारान्त अस्ति, अतः स्त्रीलिङ्ग् अस्ति, शोभनम्। अंकनी स्त्रीलिङ्ग्, अंकनी अपि स्त्रीलिङ्ग् अस्ति, शोभनम्। घटी स्त्रीलिङ्ग्, कूपी स्त्रीलिङ्ग्, दर्वी स्त्रीलिङ्ग्, बस लोकयानं नपुंसकलिङ्ग्, छत्रं नपुंसकलिङ्ग्, कंकणं नपुंसकलिङ्ग्, पुष्पं नपुंसकलिङ्ग्, फेनकं नपुंसकलिङ्ग्, शोभनम्। आसन्दः पुल्लिङ्ग्, आसन्दः पुल्लिङ्ग्, चमसः पुल्लिङ्ग्, चमसः किम् अस्ति, पुल्लिङ्ग् अस्ति। स्त्रीलिङ्ग्, नपुंसकलिङ्ग्, पुल्लिङ्ग्। पश्यन्तु किम् अस्ति, येषां शब्दानाम् अन्ते विसर्गः भवति ते शब्दाः भवन्ति पुल्लिङ्ग् शब्दाः। येषां शब्दानाम् अन्ते आ अथवा इ इत्यस्य मात्रा भवति ते शब्दाः भवन्ति स्त्रीलिङ्ग् शब्दाः। येषां शब्दानाम् अन्ते अनुस्वार अथवा मकारान्त भवति ते शब्दाः भवन्ति नपुंसकलिङ्ग् शब्दाः। स्पष्टम्? अस्तु, अस्तु। कण्डोलः, छूरिका, उत्पीठिका। अस्तु, वृक्षः पुल्लिङ्ग्। अस्तु, तर्हि अग्रे चलामः। आम् न, एषः बालकः, बालकः वा, आम्, बालिका वा, न बालिका, न बालकः। एषः शिक्षकः, शिक्षकः वा, न शिक्षकः, न चिकित्सकः। पाचकः वा, आम् पाचकः, पाचकः वा, आम् पाचकः। दूरवाणी वा, आम् दूरवाणी, दूरवाणी वा, आम् दूरवाणी। विद्यालयः वा, आम् विद्यालयः, आम् विद्यालयः। आम् अर्थात्, आम्, आम् अर्थात्, आम् अर्थात् वदन्तु कृपया सर्वे। हाँ, आम्, यस, शोभनम्। आम्, न अर्थात् न। अस्तु, रामकृष्णः वा, आम् रामकृष्णः, न रामकृष्णः, न विवेकानन्दः। अस्तु, अश्वः वा, आम् अश्वः। छुरिका वा, न लेखनी वा, न लेखनी, न छुरिका। अस्तु, आम् गायिका वा, न गायिका, न नर्तकी। अस्तु, आम् न, पश्यन्तु, आम् न, मम मुखं पश्यन्तु, मम मुखम्, आम् न, आम् न, पश्यन्तु मम ग्रीव, आम् न, ठीक है। अस्तु, अस्तु, अग्रे चलामः। अस्ति नास्ति, वृक्षः अस्ति फलं नास्ति। वयं पठितवन्तः, वृक्षः अस्ति फलं नास्ति, चषकः अस्ति जलं नास्ति,
वृष्टिः अस्ति, छत्रं नास्ति, अस्ति नास्ति। अस्तु, भवन्तः कोशः अस्ति, धनं नास्ति। भवन्तः ह्यः सम्यक् रूपेण वाक्यानि लिखितवन्तः। अस्तु, आवश्यकता नास्ति, अस्ति नास्ति, स्थालिका अस्ति, भोजनं नास्ति, अस्ति नास्ति, युवकः अस्ति, शक्तिः नास्ति, किं किम् अस्ति किं किं नास्ति भवन्तः ह्यः उक्तवन्तः। अस्तु, अत्र तत्र कुत्र, है ना, अत्र जलम् अत्र अस्ति, संगणकः अत्र अस्ति, पिञ्जः अत्र अस्ति, दूरवाणी दूरवाणी अत्र अस्ति, मार्गः तत्र अस्ति, मार्गः तत्र अस्ति, शिक्षक मार्गः तत्र अस्ति, मन्दिरं तत्र अस्ति, तत्र दूरम् अस्ति, मन्दिरं तत्र अस्ति। अत्र समर्थ गुर्जर महोदय, मम ध्वनिः न आयाति वा? मम ध्वनिः न आगच्छति वा? सम्यक् अस्ति महोदय। सम्यक् अस्ति न? अस्तु, अत्र तत्र, अत्र तत्र कुत्र, है ना, अत्र तत्र कुत्र, जलं कुत्र अस्ति, जलम् अत्र अस्ति, पिञ्जः कुत्र अस्ति, पिञ्जः अत्र अस्ति, पिञ्जः अर्थात् स्विच, व्यजनं कुत्र अस्ति, व्यजनम् अत्र अस्ति, मन्दिरं कुत्र अस्ति, मन्दिरं तत्र अस्ति, मार्गः कुत्र अस्ति, मार्गः तत्र अस्ति। अस्तु, अत्र तत्र कुत्र, अत्र तत्र कुत्र, राहुल गांधी कुत्र अस्ति, अन्यत्र। अहं जानामि अद्य सः भिण्डनगरे आसीत् निर्वाचनस्य कृते। अस्तु, नरेन्द्र मोदी कुत्र अस्ति, अन्यत्र अस्ति, किन्तु वयं न जानीमः कुत्र अस्ति, कुत्रचित् अस्ति। अस्तु, अन्यत्र, अत्र तत्र कुत्र, अन्यत्र। ईश्वरः कुत्र अस्ति, सर्वत्र, ईश्वरः कुत्र अस्ति, सर्वत्र। प्रकाशः कुत्र अस्ति, सर्वत्र। अस्ति नास्ति आम् मध्ये कः भेदः, दर्शना वैष्णव। अस्ति नास्ति, अस्ति अर्थात अस्ति, नास्ति अर्थात नास्ति। वृक्षः अस्ति, जलम फलं नास्ति, मस्तिष्कः अस्ति, बुद्धिः नास्ति, अस्ति नास्ति। भोजन स्थाली भोजनम् अस्ति, बुभुक्षा नास्ति, भोजनम् अस्ति, बुभुक्षा नास्ति, अस्ति नास्ति। किन्तु आम अर्थात आम, न अर्थात न, आम अर्थात आम, न अर्थात न। पश्यन्तु, अत्र अहं हिंदी वक्तुं न शक्नोमि। अस्माकं कक्षायाः नियमः अस्ति, वयं हिंदीं न वदामः। संस्कृत कक्षा अस्ति, अतः वयं संस्कृतमेव वदामः। भवन्तः इच्छन्ति यत् अहं हिंदी वदामि, अतः किं कुर्वन्तु, भवन्तः पृच्छन्तु चेट् मध्ये, हिंदीं वयं चेट् मध्ये भविष्यति। अस्तु, हिंदी कोऽपि वदिष्यति। पश्यन्तु, मम मम अभिनयं पश्यन्तु, अहम् अभिनयं करोमि, आम् न, अभिनयन सर्वं भवति, है ना, अभिनयन तो भवति, है ना। अस्तु, यदि भवन्तः तथापि यदि भवन्तः न शक्नुवन्ति यत् एतस्य हिंदी अर्थः कः, चेट् मध्ये लिखन्तु, भवन्तः उत्तरं प्राप्स्यन्ति। अस्तु, आम् न। पश्यन्तु, इन्द्राणी नायक भगिनी लिखितवती। अस्तु, अस्तु, अत्र तत्र कुत्र, अन्यत्र, सर्वत्र। आकाशः सर्वत्र अस्ति, वृक्षः तत्र अस्ति, उत्पीठिका तत्र अस्ति, स्यूतः अत्र अस्ति, आसन्दः अत्र अस्ति। अस्तु, युवकः अत्र अस्ति। अस्तु, अत्र प्रधानमन्त्री अन्यत्र अस्ति, जननी कुत्र अस्ति, जननी अन्यत्र अस्ति, है ना, कुत्रापि अस्ति। ईश्वरः सर्वत्र अस्ति, ईश्वरः। प्रकाशः सर्वत्र अस्ति। अस्तु, आकाशः सर्वत्र अस्ति। अत्र तत्र कुत्र, है ना। अस्तु, अग्रे चलामः। सः वेद्यः, तस्य नाम राजेशः, सः वेद्यः, तस्य नाम राजेशः। कस्य नाम राजेशः, तस्य नाम
राजेशः। सः वेद्यः, तस्य नाम राजेशः। कस्य नाम राजेशः? तस्य नाम राजेशः। सः शिक्षकः, तस्य नाम किशोरः। कस्य नाम किशोरः? तस्य नाम किशोरः। तस्य नाम प्रभाकरः। कस्य नाम प्रभाकरः? तस्य नाम प्रभाकरः। एतस्य नाम कृष्णः। कस्य नाम कृष्णः? एतस्य नाम कृष्णः। अस्तु, एतस्य नाम कृष्णः। कस्य नाम देशभक्तः? एतस्य नाम देशभक्तः। एषः देशभक्तः, एतस्य नाम चन्द्रशेखरः। एषः देशभक्तः, एतस्य नाम चन्द्रशेखर भगत सिंह, क्षम्यताम्। एतस्य नाम भगत सिंह, क्षम्यताम्। एतस्य नाम भगत सिंह। कस्य नाम भगत सिंह? एतस्य नाम भगत सिंह। अस्तु, एषः वैज्ञानिकः, एतस्य नाम अब्दुल कलामः। एषः वैज्ञानिकः, एतस्य नाम अब्दुल कलामः। कस्य नाम अब्दुल कलामः? एतस्य नाम अब्दुल कलामः। अस्तु, पश्यन्तु, तस्य एतस्य, तस्य नाम एतस्य नाम, तस्य नाम एतस्य नाम। यदि दूरम् अस्ति तर्हि तस्य, यदि समीपम् अस्ति तर्हि एतस्य। तस्य एतस्य एतस्य अर्थः कः? कृपया चेट् मध्ये लिखन्तु, अर्थः कः? एषः शिक्षकः, एतस्य नाम दिलीपः। अस्तु महोदय, वायुः, गेस् अर्थात् वायुः, एतस्य नाम देश। अस्तु, शोभनम्। प्रखर महोदय, दर्शना वैष्णो, इंद्राणी नायक। अस्तु, अहं सर्वेषां टिप्पणीं पश्यामि। अस्तु, पश्यन्तु, कस्य नाम विवेकानन्दः? तस्य नाम विवेकानन्दः। एतस्य नाम, कस्य नाम भगत सिंह? एतस्य नाम भगत सिंह। कस्य नाम राणा प्रतापः? तस्य नाम राणा प्रतापः। कस्य नाम अब्दुल कलामः? एतस्य नाम अब्दुल कलामः। कस्य नाम श्री कृष्णः? एतस्य नाम तस्य नाम श्री कृष्णः। अस्तु, कस्य नाम विक्रमादित्यः? एतस्य नाम विक्रमादित्यः। अस्तु, तस्य एतस्य कस्य, है ना? सा शिक्षिका, तस्याः नाम रमा। कस्याः नाम रमा? तस्याः नाम रमा। सा वेद्या, तस्याः नाम प्रभा। कस्याः नाम प्रभा? तस्याः नाम प्रभा। तस्याः नाम नंदनी। कस्याः नाम नंदनी? तस्याः नाम नंदनी। एतस्याः नाम शारदा। कस्याः नाम शारदा? एतस्याः नाम शारदा। एषा वैज्ञानिका, एतस्याः नाम कल्पना। कस्याः नाम कल्पना? एतस्याः नाम कल्पना। एषा वीरांगना, एतस्याः नाम लक्ष्मीबाई। अस्तु, कस्याः नाम लक्ष्मीबाई? एतस्याः तस्याः एतस्याः कस्याः, तस्याः एतस्याः कस्याः। अस्तु, यदि दूरम् अस्ति तर्हि तस्याः, यदि समीपम् अस्ति तर्हि एतस्याः। अस्तु, कस्याः नाम सरस्वती? तस्याः नाम सरस्वती। कस्याः नाम गायत्री? एतस्याः नाम गायत्री। अस्तु, कस्याः नाम लता? तस्याः नाम लता। अस्तु, कस्याः नाम दुर्गावती? एतस्याः नाम दुर्गावती। अस्तु, कस्याः नाम अहल्या? तस्याः नाम अहल्या। तस्याः। कस्याः नाम सुषमा? एतस्याः नाम सुषमा। अस्तु, तस्य एतस्य कस्य? तस्याः एतस्याः कस्याः। एतस्य भवन्तः स्क्रीन्शाट् स्वीकर्तुं शक्नुवन्ति। तस्य एतस्य, तस्याः एतस्याः। तस्य एतस्य पुल्लिङ्गस्य कृते अस्ति, तस्याः एतस्याः स्त्रीलिङ्गस्य कृते अस्ति। अस्तु, उत्तरनीया। अस्तु, तस्य एतस्य कस्य? मम, मम लेखनी।
मम मम लेखनी, मम कार्यानं, मम सङ्गणकः, मम गृहम्। अस्तु, मम मम अर्थात मम, मम भवतः, भवतः भवतः हस्तः, भवतः लेखनी, भवतः घटी, भवतः नाम, भवतः युतकम, भवतः भवत्याः हस्तः, भवत्याः लेखनी, भवत्याः घटी, भवत्याः नाम, भवत्याः, मम भवतः भवत्याः, मम मम भवतः भवत्याः, मम भवतः भवत्याः। अस्तु, भवतः अर्थात, भवतः अर्थात और भवत्याः अर्थात भवतः। हाँ, शोभनम बताओ। आशा जैन, अरविंद पाठक, मोहम्मद हसन शेख, दिशा, ज्योति भगिनी, नीलिमा अग्रवाल भगिनी, जयश्री भगिनी, अथर्व सिंह राजपूत महोदय, शोभनम बताओ। भवतः भवत्याः मम। अस्तु, भवतः भवत्याः मम। अस्तु, अस्तु। इदानीं षष्ठीविभक्ति पठामः एकवारं। दशरथस्य पुत्रः रामः, शिवस्य पुत्रः गणेशः, पाण्डुराजस्य पुत्रः अर्जुनः, वसुदेवस्य पुत्रः कृष्णः, बिन्दुसारस्य पुत्रः अशोकः, रावणस्य पुत्रः अक्षः। पश्यन्तु, एतत् किम्, एषा किम् अस्ति? एषा अस्ति षष्ठीविभक्ति। का अस्ति एषा? एषा अस्ति षष्ठीविभक्ति। षष्ठीविभक्ति वयं पठामः तर्हि षष्ठीविभक्त्याः कृते किम् आवश्यकं भवति? दशरथः दशरथस्य, शिवः शिवस्य, पाण्डुराजः पाण्डुराजस्य, वसुदेवः वसुदेवस्य, बिन्दुसारः बिन्दुसारस्य, रावणः रावणस्य, पुत्रः पुत्रस्य, रामः रामस्य, गणेशः गणेशस्य, अर्जुनः अर्जुनस्य, कृष्णः कृष्णस्य, अशोकः अशोकस्य, अक्षः अक्षस्य। अस्तु, स्पष्टम्? दशरथस्य, शिवस्य, पाण्डुराजस्य, वसुदेवस्य, बिन्दुराजस्य, रावणस्य। अस्तु, अस्तु। इदानीम् अधिकं समयं न स्वीकरोमि, वयं साक्षात् अग्रे चलामः। कौशल्यायाः पतिः दशरथः, उमायाः पतिः शिवः, सुभद्रायाः पतिः अर्जुनः, अरुन्धत्याः पतिः वसिष्ठः, कुन्त्याः पतिः पाण्डुराजः, मन्दोदर्याः पतिः रावणः। पश्यन्तु, कौशल्या कौशल्यायाः, उमा उमायाः, सुभद्रा सुभद्रायाः, अरुन्धती अरुन्धत्याः, कुन्ती कुन्त्याः, मन्दोदरी मन्दोदर्याः। एषा अस्ति षष्ठीविभक्ति। का अस्ति एषा? एषा अस्ति षष्ठीविभक्ति। भीमस्य पुत्रः घटोत्कचः। प्रखर महोदय, शोभनं बोधम्। अस्तु, कौशल्या कौशल्यायाः, उमा उमायाः, सुभद्रा सुभद्रायाः, अरुन्धती अरुन्धत्याः, कुन्ती कुन्त्याः, मन्दोदरी मन्दोदर्याः। अस्तु, गंगा गंगायाः, सुमित्रा सुमित्रायाः, देवकी देवक्याः, पार्वती पार्वत्याः, कुन्ती कुन्त्याः, केकई केकय्याः, केकई केकय्याः। अस्तु, गंगायाः पुत्रः भीष्मः, सुमित्रायाः पुत्रः लक्ष्मणः, केकय्याः पुत्रः कृष्णः, पार्वत्याः पुत्रः गणेशः, कुन्त्याः पुत्रः कर्णः, केकय्याः पुत्रः भरतः। एतस्य विपरीतं किं भविष्यति? भीष्मस्य माता गंगा, लक्ष्मणस्य माता सुमित्रा, कृष्णस्य माता देवकी,
गणेशस्य माता पार्वती, कर्णस्य माता कुन्ती, भरतस्य माता केकयी। अस्तु यदि पुल्लिंग अस्ति तर्हि भीष्मस्य, लक्ष्मणस्य, कृष्णस्य, गणेशस्य, कर्णस्य, भरतस्य। यदि स्त्रीलिंग अस्ति तर्हि गंगायाः, सुमित्रायाः, केकय्याः, पार्वत्याः, कुन्त्याः, केकय्याः। अस्तु रामः रामस्य, सीता सीतायाः, सीता तर्हि किमस्ति सीतायाः। ये ऊपर नहीं जा रहा यार, ऊपर सीता सीतायाः। अस्तु सीता सीतायाः, देवकी देवक्याः, रामस्य पत्नी सीता, सीतायाः पतिः रामः। अस्तु रामायणस्य लेखकः वाल्मीकिः, रामायणस्य लेखकः वाल्मीकिः। अस्तु रामायणस्य लेखकः वाल्मीकिः। वनस्य राजा सिंह। कोई पढ़ेगा? किसको कस्य कृते अवसरं दीयेत्? दिशा भगिनी। अस्तु दिशा भगिनी पठतु। दिशा रविकुमार। यस सर। रामायणस्य लेखकः दिशा वाल्मीकि। भगिनी भवत्याः वीडियो ऑडियो बंद अस्ति। पठतु। रामायणस्य लेखकः वाल्मीकिः, वनस्य राजा सिंहः, भारतस्य प्रधानमन्त्री नरेन्द्रः, नगरस्य मन्त्री गणेशः, मन्दिरस्य अर्चकः श्रीधरः, संघटनस्य प्रमुखः केशवः। संघटनस्य प्रमुखः केशवः। दिशा भगिनी भगिनी भवती कुतः अस्ति? नगरस्य नाम किम् अस्ति भवत्याः? हाँ भवती कुत्र निवसति? कुत्र? नगरस्य नाम किम् अस्ति? अहम् इंदौर नगरस्य वसति। अरे वाह, बहु शोभनं। भवती सक्रिया अस्ति, उत्तमम्। उत्तमम्। अस्तु रामायणं रामायणस्य, वनं वनस्य, भारतं भारतस्य, नगरं नगरस्य, मन्दिरं मन्दिरस्य, संघटनं संघटनस्य। अस्तु कृष्णः कृष्णस्य, मीरा मीरायाः, नंदनी नंदन्याः। अस्तु पुस्तकं पुस्तकस्य। अस्तु एक बार अभ्यासं कुर्मः। मैं अभी सबको अनम्यूट कर रहा हूँ, ठीक है? केवल 5 मिनट के लिए। अहं वदामि प्रथमा, भवन्तः वदिष्यन्ति षष्ठी। अस्तु सबने साथ में बोलना, ठीक है? चेतनः चेतनस्य, लेखकः लेखकस्य, रामः अभिषेकः संजयः दिलीपः मोहितः शोभनं। नीतायाः बीना बीनायाः शोभनं। ज्योत्सना ज्योत्सनायाः शोभनं। आशा आशया। पुस्तकं
पुस्तकस्य पुस्तकं पुस्तकस्य भारतं भारतस्य भारतं भारतस्य शोभनम् उत्तमम्। तो टाइम हो गया क्या? मीरा मीरायाः मीरायाः शोभनम् उत्तमम्। अस्तु अधः इदानीं समयः समाप्तः है ना। सुखं किं किम् आवश्यकं? सुखम् आवश्यकं, सुखम् आवश्यकं, धनम् आवश्यकं, धनम् आवश्यकं, आरोग्यम् आवश्यकं, गृहम् आवश्यकं, भोजनम् आवश्यकं। सच में भूल गई है। किं किं मास्तु, किं किं मास्तु पश्यन्तु। औषधम् औषधम् आवश्यकं वा मास्तु? औषधं मास्तु। दुःखं मास्तु, कष्टं मास्तु, कोपः मास्तु, विघ्नं मास्तु। अस्तु, आवश्यकं मास्तु, सुखम् आवश्यकं, धनम् आवश्यकं, आरोग्यम् आवश्यकं, आरोग्यम् आवश्यकं, भोजनम् आवश्यकं, औषधं मास्तु, दुःखं मास्तु, कष्टं मास्तु, कोपः मास्तु, विघ्नं मास्तु। अस्तु, किं किम् आवश्यकं, किं किं मास्तु। अस्तु, अध्ययनम्। अस्तु, आप सब लोग बोलना है ना, मिलके बोलना, ठीक है सब लोग। मैं सबको अनम्यूट कर रहा हूँ। अध्ययनम् आवश्यकम् भजनम् योगासनम् योगासनम् आवश्यकम्, युद्धम् युद्धं मास्तु, दुर्व्यवहारः दुर्व्यवहारः मास्तु, असत्य भाषणम् आलस्यम् चिंतनम् सच्चरित्रम् सच्चरित्रम् कुचरित्रम् भोजनम् कलहम् आवश्यकं मास्तु। एकम एकम वाक्यम शीघ्रम चेट मध्ये। कोई बोलेगा नहीं, सबको लिखना है। हम सभी मैं सबको म्यूट कर रहा हूँ, सर पे लिखन दो। आवश्यकं मास्तु। अस्तु हाँ अस्तु, आवश्यकं मास्तु। लिखन्ति वा न लिखन्ति सर्वे? हाँ, मित्रम आवश्यकम, भोजनम आवश्यकम, पठनम आवश्यकम, प्रार्थना आवश्यकी। वर्षा पांडे भगिनी प्रार्थना आवश्यकी, प्रगति आवश्यकी। उमा भगिनी प्रगति आवश्यकी। प्रगति स्त्रीलिंग शब्द अस्ति न, अतः आवश्यकी। जलम आवश्यकम, दुःखम मास्तु, योगासनम आवश्यकम,
जया जया भगिनी आरोग्यम् आवश्यकं शोभनं। श्रिया संस्कृतम् आवश्यकं न आङ्ग्लभाषा अपि आवश्यकं चिन्ता मास्तु चिन्ता मास्तु। पूजा आवश्यकी वायुः आवश्यकं फलम् आवश्यकम् अज्ञानं मास्तु सुखम आवश्यकम चुगली मास्तु। अरे वाह वर्षा भगिनी बहुत उत्तम चुगली मास्तु। जिम मास्तु न जिम अपि आवश्यकं जीवनम गृहम आवश्यकं रोटिका आवश्यकी कल्पना दुबे भगिनी रोटिका आवश्यकी ज्ञानम आवश्यकं वैजयन्ती कर्णे कोपः मास्तु। अर्चना जोशी भजनम आवश्यकं लीना भगिनी प्रेम आवश्यकम आवश्यकः धनम आवश्यकं कलहं मास्तु शोभनं। जम्बाई भगिनी पुस्तकम् आवश्यकं विश्रामम् आवश्यकं पठनम् आवश्यकं वार्तालापम् आवश्यकं जलम् आवश्यकम्। अस्तु आवश्यकं मास्तु अस्तु रोदनं मास्तु दुःखं मास्तु वार्ता आवश्यकी अशोकवन महोदय वार्ता आवश्यकी शोभनम् उत्तम। अस्तु अग्रे चलामः तर्हि स्नेहा मालविया इंटरनेट आवश्यकम अंतर्जालम इंटरनेट बोलते अंतर्जालम प्रज्ञा आवश्यकी क्रोधम मास्तु शोभनम लेखनी उत्तम। अस्तु युवकः किं करोति युवकः किं करोति युवकः गच्छति युवकः आगच्छति युवकः पठति युवकः लिखति युवकः बालिका किं करोति बालिका खादति युवकः पीबति बालकः क्रीडति युवकः उत्तिष्ठति युवकः उपविशति। अस्तु बालकः वदति बालिका शृणोति बालकः पश्यति बालकः ददाति एषः स्वीकरोति। अस्तु चलति अस्तु युवकः चलति अश्वः धावति शिक्षिका दर्शयति बालिका नमति। अस्तु ति युवकः किं करोति युवकः गच्छति युवकः किं करोति युवकः गच्छति बालिका बालकः किं करोति बालकः आगच्छति बालकः किं करोति बालकः आगच्छति। अस्तु बालकः किं करोति बालकः क्रीडति बालकः किं करोति बालकः क्रीडति। अस्तु युवकः किं करोति युवकः उपविशति युवकः किं करोति युवकः उपविशति युवकः किं करोति युवकः उत्तिष्ठति युवकः उपविशति। अस्तु अश्वः किं करोति अश्वः धावति अश्वः किं करोति अश्वः धावति बालकः किं करोति बालकः पश्यति बालकः किं करोति बालकः पश्यति बालिका किं करोति बालिका नमति बालिका किं करोति बालिका नम एषः किं करोति एषः ददाति एषः किं करोति एषः स्वीकरोति एषः किं करोति एषः स्वीकरोति। अस्तु एषः स्वीकरोति श्रीश भवान् किं करोति अहं गच्छामि भगोरी भवती किं करोति अहं गच्छामि भवान् किं करोति अहं खादामि भवान् किं करोति अहं पठामि अहं खादामि भवती किं करोति अहं खादामि अहं हसामि
पश्यन्तु स्वस्य कृते यदा यत्र अहम् अस्ति तर्हि किं गच्छति मि। यदि रामः अस्ति, सीता अस्ति, बालकः अस्ति, बालिका अस्ति, या भवान् अस्ति, भवती अस्ति, सः अस्ति, सा अस्ति, एषः अस्ति, एषा अस्ति, या कस्यापि नाम अस्ति तर्हि किम् आगमिष्यति ति। रामः गच्छति, सीता आगच्छति, बालकः पठति, बालिका लिखति, एषः उत्तिष्ठति, एषः उपविशति। अस्तु, गच्छति, आगच्छति, पठति, लिखति, उत्तिष्ठति, उपविशति। यदि कोऽपि अन्यः अस्ति तर्हि ति। यदि वयं स्वस्य कृते वार्तां कुर्मः, यदा अहं गच्छामि, अहम् आगच्छामि, अहं पठामि, अहं लिखामि, अहम् उत्तिष्ठामि, अहम् उपविशामि, अहं हसामि, अहं वदामि, अहं रुदामि। अस्तु, सः गच्छति, सः गच्छति, सः लिखति, सः पठति, सः वदति, सः खादति। अस्तु, अहं लिखामि, अहं वदामि, अहं हसामि, अहं चलामि, अहं गायामि। अस्तु, इदानीं भवन्तः एकमेकं वाक्यं लिखन्तु शीघ्रं शीघ्रम्। अहं खादामि, अहं वदामि, अहं हसामि, अहं चलामि, अहं रोदामि। एकमेकं वाक्यं शीघ्रं शीघ्रम्। अहं नमामि, शोभनम्। अहं तिष्ठामि, अहं हसामि। चेतन महोदय वदति, अहं न वदामि। हाँ, शोभनम्। अहं पठामि, रमादेवी भगिनी, रवि। हाँ, शोभनम्। अहं पठामि, शोभनम्, उत्तमम्। अहं पश्यामि, अहं गायामि, शोभनम्। अहं नमामि, सम्भवतम्। अहं पचामि, अहं लिखामि, अहं लिखामि, शोभनम्। अहं लिखामि, अहं नृत्यामि, उत्तमम्। अहं पचामि, शोभनम्, सम्भवतम्। अहं गच्छामि, उत्तमम्। अहं नृत्यामि, अहं ददामि, अहं नमामि, शोभनम्, उत्तमम्। अहं चिन्तयामि, अहं अहं नमामि, उत्तमम्। अहं स्वीकरोमि, शोभनम्। अहं लिखामि, शोभनम्, अत्युत्तमम्, शोभनम्। अस्तु, सः लिखति, सः हसति, सः वदति, सः गायति। अस्तु, ने अहं पिबति, ने अहं पिबामि। मिनरल काटने का अहं पिबामि, है ना? सः रोदति, सः धावति, नीलिमा अग्रवाल, सः धावति। अहं वज्रामि, अहं नयामि, अर्चना जोशी भगिनी, शोभनम्। अस्तु, शोभनम्, उत्तमम्। अग्रे चलामः तर्हि। अस्तु, यदा वयं आज्ञां दद्मः तदा किं? कृपया आगच्छतु, कृपया स्वीकरोतु, आगच्छतु, गच्छतु, करोतु, हसतु, लिखतु, वदतु, उपविशतु, पठतु, पश्यतु। अस्तु, यदा वयम् आज्ञां दद्मः तदा किम् अस्ति? तु। यदा वयम् आज्ञां दद्मः तदा किं भवति? तु, है ना? अस्तु, कृपया भवान् आगच्छतु, है ना? पठतु, वदतु, उपविशतु, चलतु, गायतु, हसतु, रोदतु। अस्तु, यत्र वयम् आज्ञां दद्मः तदा तत्र तु। एक निमिष। अस्तु, उत्तमम्। तु स्पष्टमस्ति? तु, यत्र वयं किमपि वदामः, आज्ञां दद्मः अथवा प्रार्थनां कुर्मः,
तत्र गच्छति तु। अग्रे चलामः। एषः आदरयुक्तः प्रयोगः अस्ति, अतः प्रयोगसमये संकोचः न कर्तव्यः। अस्तु। रामः पठति, अहं पठामि, भवान् पठतु। अस्तु। रामः पठति, अहं पठामि, भवान् पठतु। अस्तु। कृपया कोऽपि पठतु एकवारम्। अनी भगिनी पठतु, अनी भगिनी पठतु। बालकः गच्छति, बालकः पठति, बालकः लिखति, बालकः खादति, बालकः पिबति, बालकः क्रीडति, अहं गच्छामि, अहं पठामि, अहं लिखामि, अहं खादामि, अहं पिबामि, अहं क्रीडामि, भवान् गच्छतु, भवान् पठतु, भवान् लिखतु, भवान् खादतु, भवान् पिबतु, भवान् क्रीडतु। बहु शोभनं, बहु उत्तमम्, अत्युत्तमम्। पश्यन्तु, भवन्तः एतस्य स्क्रीन्शाट् स्वीकुर्वन्तु, स्क्रीन्शाट् तस्य। अस्तु, स्वीकृतवन्तः? अस्तु, बालकः, सः, एषः, कः, भवान्, गच्छति मी, गच्छति मी। अस्तु, अहम के साथ में होगा मी, बाकी सबके साथ में होगा ती। अस्तु, अग्रे चलामः। संख्या एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश। अस्तु, एकादश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतम्। अस्तु, अस्तु, तर्हि एकवारं समयं पश्यन्तु। एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः। कोऽपि वदिष्यति वा गणना? श्रिय पाठक वदतु एकवारं गणना संख्या वदतु एकवारम्। आम् महोदय। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। अग्रे एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः। उत्तमम्। अस्तु, वयम् अग्रे चलामः। इदानीं बहु अधिकः समयः अद्य नष्टः जातः। समयः, समयः कः अस्ति? समयः कः?
पंचवादनम शोभनम समय अस्ति पंचवादनम समय कः समय कः लिखन्तु पश्यामि कः प्रथम वारं लिखति ज्योति भगिनी षड्वादनम लोकेश महोदय षड्वादनम शोभनम षड्वादनम समय कः अग्रे समय कः समय कः सप्तवादनम शोभनम समय अस्ति सप्तवादनम उत्तमम् समय कः समय अस्ति नववादनम शोभनम उत्तमम् समय कः समय अष्टवादनम दशवादनम पंचवादनम अस्तु समय कः वदतु समय कः समय कः सपाद पंचवादनम दर्शन वैष्णव भूषण सपाद पंचवादनम जय श्री भगिनी सपाद पंचवादनम उत्तम अजय महोदय लिखितवान् सपाद पंचवादनम उत्तम समय कः सपाद अष्टवादनम समय कः सपाद अष्टवादनम सपाद नववादनम अस्तु अस्तु सार्ध षड्वादनम समय कः सार्ध षड्वादनम सार्ध षड्वादनम दीपा रानी भगिनी सपाद नववादनम अस्तु शोभनम समय कः पादोन नववादनम समय कः पादोन नववादनम पादोन नववादनम शोभनम सार्ध अष्टवादनम समय अस्ति सार्ध अष्टवादनम शोभनम समय कः अस्ति समय कः अस्ति सार्ध सार्ध ज्योति भगिनी अहं स्पष्टं करोमि चिन्ता मास्तु सप्तवादनम सार्ध सप्तवादनम समय अस्ति सार्ध सप्तवादनम पश्यन्तु पुनः एकवारं वदामि अहं सार्ध नववादनम सार्ध नववादनम सार्ध दशवादनम सार्ध पंचवादनम अस्तु समय कः अस्ति पादोन पंचवादनम समय कः अस्ति पादोन पंचवादनम पादोन षट्वादनम पादोन अष्टवादनम पादोन सप्तवादनम पादोन नववादनम पादोन दशवादनम पादोन पंचवादनम अस्तु पश्यन्तु पंचवादनम
चलो भाई। पंचवादनम, सपाद पंचवादनम, सार्ध पंचवादनम, पादोन षड्वादनम। अस्तु, एकवारम् एतस्य स्क्रीन्शाट् स्वीकुर्वन्तु। पंचवादनम, सपाद पंचवादनम, सार्ध पंचवादनम, पादोन षड्वादनम। एतस्य स्क्रीन्शाट् सर्वे शीघ्रं स्वीकुर्वन्तु अथवा पुस्तिकायां लिखन्तु। एतत् बहु अमूल्यमस्ति, बहु महत्वपूर्णमस्ति। यदि भवन्तः घटिं द्रष्टुम् इच्छन्ति, यदि भवन्तः समयं ज्ञातुम् इच्छन्ति, तर्हि एतस्य ज्ञानं भवेत्। यत् संस्कृतभाषायां वयं समयं कथं पश्यामः, समयः महत्वपूर्णः अस्ति, अतः समयस्य अवधानं भवेत्। अस्तु अस्तु, समूहे एकवारम् आगमिष्यति, चिन्ता मास्तु। अस्तु अस्तु, भवन्तः अस्माकं समीपे पुस्तकानि सन्ति। अभ्यासपुस्तकम्, एतस्य मूल्यमस्ति 30 रूप्यकाणि। एकमस्ति अभ्यासपुस्तकम्, एतस्य मूल्यमस्ति 50 रूप्यकाणि। भाषाप्रवेश, एतस्य मूल्यमस्ति 1,30,100 शताधिक। अस्तु अस्तु, तर्हि वयम् अग्रे चलामः इदानीम्। अस्तु, इदानीं कक्षा समाप्ता नास्ति, वयम् अग्रे चलामः। किम् अस्ति एतत् अस्माकं, ये कल की योजना थी हमारी, जिसे हम आज कर रहे हैं। अस्तु, इदानीम् अस्ति अस्माकं द्वितीयदिनस्य पाठ्यक्रमः। अस्तु, वयं पुनः अभ्यासः तु कृतवन्तः। अस्तु, एकवारं पुनः पश्यन्तु। एषः बालकः, एषः स्यूतः, एषः आसन्दः, एषः दन्तकुर्चः। अस्तु, एषा बालिका, एषा पेटिका, एषा माला, एषा द्विचक्रिका। अस्तु, एषा जननी, एषा एषा लेखनी, एषा दर्वी, एषा अंकनी। स्त्रीलिङ्ग शब्दः अस्ति, अतः एषा नपुंसकलिङ्गः अस्ति, अतः म। एतत् व्यजनम्, एतत् फेनकम्, एतत् कङ्कणम्, एतत् उद्यानम्। अस्तु, पश्यन्तु किमस्ति। एषः, एषा, एतत् कः वदिष्यति? अच्छा, आपको मेरी स्क्रीन दिख रही है? और आपको मेरी स्क्रीन दिख रही है? अस्तु, क्षम्यताम्। एकवारं पुनः पश्यामः। एषः दन्तकुर्चः, एषा बालिका, एषा पेटिका, एषा माला, एषा द्विचक्रिका, एषा जननी, एषा लेखनी, एषा दर्वी, एषा अंकनी। अस्तु, एतत् व्यजनम्, एतत् फेनकम्, एतत् कङ्कणम्, एतत् उद्यानम्। अस्तु, पश्यन्तु। इदानीम् अहम् अवसरं ददामि कस्मै अथवा कस्यै देवामी सक्सेना भगिनी, कृपया रिक्त स्थानं पूरयतु। बालकः, रिक्तस्थानं पूरयतु भगिनी, देव्यां भगिनी। एषः बालकः, एतत् घटी, एतत् शीतकम्, एतत् कण्डुकम्, एषा अवकारिका। अवकारिका, शोभनम्, उत्तमम्।
एषा अवकलिका उत्तमम्। इदानीं वदिष्यति कः? इदानीं ज्योति भगिनी, ज्योति भारोस्कर भगिनी पठतु। एषा कूपी, एषा कूपी, एषः कृष्णफलकम्, एषा कूपी, अग्रे एतत् कृष्णफलकम्, एतत् कृष्णफलकं शोभनम्, एषा उत्पीठिका, एषा उत्पीठिका, एषः वृक्षः, एषः वृक्षः, एतत् वाहनम्, एतत् वाहनम्, वाहनं शोभनम्, एतत् वाहनं बहु पश्यन्तु। येषां ये वीडियो ऑन अस्ति अथवा ये सक्रियाः सन्ति अहं तेषां कृते एव अवसरं ददामि। अस्तु, अस्तु पश्यामः। युवकः, इदानीं वयं पठामः एकवचनं बहुवचनम्। अस्तु, किं पठामः? एकवचनं बहुवचनं, सिंगुलर प्लूरल। युवकः, युवकाः, सैनिकः, सैनिकाः, सैनिकः, सैनिकाः। एकवचनं चिकित्सकः, चिकित्सकाः, चिकित्सकः एकवचनं, चिकित्सकाः बहुवचनं। पाचकः, पाचिकाः, पाचकः एकवचनं, पाचकाः बहुवचनं। पाचकः एकवचनं, पाचकाः बहुवचनम्। अस्तु, पाचकः, पाचकाः। वृक्षः, वृक्षाः, वृक्षः, वृक्षाः। स्यूतः, स्यूताः। अस्तु, पश्यन्तु। आरक्षकः, आरक्षकाः, अर्चकः, अर्चकाः, छात्रः, छात्राः, मार्गः, मार्गाः। एक निमिष। अस्तु, आरक्षकः, आरक्षकाः, अर्चकः, अर्चकाः, छात्रः, छात्राः, मार्गः, मार्गाः, आसन्दः, आसन्दाः, ग्रामः, ग्रामाः। एकवचनं बहुवचनम्। अस्तु, अस्तु अहं वदामि एकवचनं, भवन्तः वदिष्यन्ति बहुवचनम्। अस्तु, अहं वदामि एकवचनं, भवन्तः वदिष्यन्ति बहुवचनम्। इदानीं वयं वार्तां कुर्मः केवलं पुल्लिङ्गस्य कृते। इदानीं स्त्रीलिङ्गस्य कृते वार्तां न कुर्मः। अस्तु, अनम्यूट् करोमि अहं सर्वान्, केवल 2 मिनट के लिए बस। लेखकः, लेखकाः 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 शोभनं। वादकः, वादकाः वादकाः। ये सर्वे सब जागरण। चित्रकारः, चित्रकाराः, चित्रकाराः, गायकः, गायकः, सैनिकः, सैनिकाः, सैनिकः, रामः,
रामः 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 चषकः चषकः चषकाः करूँ क्या और तुम बोले तो पश्यन्तु अग्रे चलामः इदानीम् अरे गलत हाँ पश्यन्तु हाँ शिक्षिका शिक्षिकाः शिक्षिका शिक्षिकाः बालिका बालिकाः बालिका बालिकाः माला मालाः माला मालाः कपाटिका कपाटिकाः कपाटिका एषा कपाटिका कपाटिकाः वेद्या वेद्याः आरक्षिका आरक्षिकाः महिला महिलाः स्थालिका स्थालिकाः पेटिका पेटिकाः शाटिका शाटिकाः स्पष्टं वेद्या वेद्याः आरक्षिका आरक्षिकाः महिला महिलाः स्थालिका स्थालिकाः पेटिका पेटिकाः शाटिका शाटिकाः पश्यन्तु जननी जननी जनन्यः जननी जनन्यः पुत्री पुत्र्यः पुत्री पुत्र्यः नर्तकी नर्तक्यः नर्तकी नर्तक्यः तपस्विनी तपस्विन्यः तपस्विनी तपस्विन्यः द्रोणी द्रोण्यः द्रोणी द्रोण्यः द्रोण्यः लेखनी लेखनी लेखन्यः लेखनी लेखन्यः अंकनी अंकन्यः घटी घट्यः नदी नद्यः नगरी नगर्यः कर्तरी कर्तर्यः अस्तु पुष्पं पुष्पं पुष्पाणि कंकणं कंकणानि कंकणं कंकणानि फलं फलानि फलं फलानि करवस्त्रं करवस्त्राणि करवस्त्रं करवस्त्राणि पश्यन्तु पुस्तकं पुस्तकानि फलं फलानि सर आवाज नहीं आ रही है माधुरी भगिनी आवाज नहीं आ रही है माधुरी भगिनी इदानीम् आगच्छति ध्वनि वा कर्तारे अर्थात किम कर्तारे कर्तारे कहाँ बोला मैंने पुस्तकं पुस्तकानि फलं फलानि अस्तु वाहनं वाहनानि वाहनं वाहनानि दिनं दिनानि कन्दुकं कन्दुकानि अस्तु प्रश्न पुल्लिंग दीपः दीपाः स्त्रीलिंग मध्ये माला मालाः देवी देव्यः नपुंसकलिंग मध्ये फलं फलानि भवन्तः कृपया एतस्य स्क्रीन्शाट् स्वीकुर्वन्तु अथवा लिखन्तु एषः संक्षिप्तसारः अस्ति एकवचनं बहुवचनस्य दीपः दीपाः
माला मालाः, देवी देव्यः, फलं फलानि। इदानीमहं वदामि, भवन्तः एकवचनं वदामि, भवन्तः बहुवचनं वदिष्यन्ति। अस्तु? पश्यन्तु, वृक्षः वृक्षाः, लता लताः, लेखनी लेखन्यः, भवनं भवनानि भवनं भवनानि, हस्तः हस्ताः, महिला महिलाः, चित्राणि बहुवचनम् एकवचनं भविष्यति चित्रम्। अस्तु? चेतनः। अच्छा, आपको कब से मेरी आवाज आ रही थी कि आपसे भी? आपको मैं कब से बोल रहा हूँ? शायद मैं म्यूट तो नहीं था? नहीं नहीं, आवाज थी। आवाज थी ना? अस्तु अस्तु। जनकः जनकाः लेखकः लेखकः, लेखकाः पत्रं वस्त्राणि पत्राणि पत्रं पत्राणि, लेखनी लेखन्यः लेखनी लेखन्यः, वर्णः स्वर्णः बालकः बालकः बालिकाः, शोभनम्। नगरं नगराणि, भवनं भवनानि, भवनानि, चित्रं चित्राणि चित्राणि, आसन्दः मार्गः मार्गाः, उत्तमम्। कूपी व्यजनं व्यजनं, व्यजनानि, दूरदर्शनं उत्तमम्। वाहनं दीपः दीपः छात्रः छात्राः, शोभनम्। पुस्तकं पुस्तकानि, वातायनं विंडो, वातायनं
वातायनानि उत्तमम् अस्तु दूरवाणी हा? दूरवाणी दूरवाणी समय किम भवति सः बालकः ते ते बालिका सः बा- सः बालकः ते ते बा बालकाः सः बालकः ते बालकाः ते बालकः के बालकाः ते ते बालकाः बालकाः सः बालकः वृक्षः सः वृक्षः ते ते वृक्षाः सः ते वृक्षः वृक्षाः ते वृक्षाः सः वृक्षः ते वृक्षाः के वृक्षाः ते ते वृक्ष वृक्षाः सः एकवचनं वृक्षाः सः सः बहुवचनं वृक्षाः ते एकवचनं सः बहुवचनं ते सः बालकः ते बालकाः कौन पढ़ेगा महेंद्र महोदय पठतु एकवारं महेंद्र महोदय कुत्र अस्ति कृपया हस्तम् उन्नयतु महेंद्र महोदय पठतु एकवारं सः बालकः ते बालकाः सः वैद्यः ते वैद्याः सः आरक्षकः ते आरक्षकाः सः अर्चकः ते अर्चकाः सः छात्रः ते छात्राः सः शिक्षकः ते शिक्षकाः आम् शोभनम् उत्तमं सः शिक्षकः ते शिक्षकाः सः ते सः एकवचनं ते बहुवचनं सः एकवचनं ते बहुवचनं पश्यन्तु सा बालिका ताः बालिकाः सा बालिका ताः बालिकाः काः बालिकाः ताः बालिकाः सा शिक्षिका ताः शिक्षिकाः सा शिक्षिका ताः शिक्षिकाः काः शिक्षिकाः ताः शिक्षिकाः एकवचनं सा बहुवचनं ताः एकवचनं सा बहुवचनं ताः सा ताः नीलिमा अग्रवाल कृपया पठतु एकवारं सा शिक्षिकाः ता ता शिक्षिका ताः शिक्षिकाः सा वैद्या सा ताः वैद्याः सा आरक्षिका ताः आरक्षिकाः सा तन्त्रज्ञा ताः तन्त्रज्ञाः सा महिला साः महिलाः सा पाचिका ताः पाचिकाः शोभनम् उत्तमं सा ताः सा शिक्षिका ताः शिक्षिकाः सा वेद्या ताः वेद्या स्पष्टमस्ति यदि पुल्लिङ्ग् अस्ति तर्हि सः एकवचनं ते बहुवचनं स्त्रीलिङ्ग् मध्ये सा एकवचनं ताः बहुवचनं पश्यन्तु सा गृहिणी ताः गृहिण्यः काः गृहिण्यः ताः गृहिण्यः सा जननी ताः जनन्यः सा जननी ताः जनन्यः काः जनन्यः ताः जनन्यः एकवचनं सा बहुवचनं ताः एकवचनं सा बहुवचनं ताः पश्यन्तु कः पठिष्यति एकवारम् अथर्व सिंह राजपूत अथर्व महोदय पठतु सा भगिनी ताः भगिन्यः सा जननी ताः जनन्यः सा नर् नर्तकी ताः नर्तक्यः सा अभिनेत्री ताः अभिनेत्र्यः सा तपस्विनी ताः तपस्विन्यः
सा देवी ताः देव्यः। उत्तम, शोभनम। सा भगिनी ताः भगिन्यः, सा जननी ताः जनन्यः, सा नर्तकी ताः नर्तक्यः, सा अभिनेत्री ताः अभिनेत्र्यः, सा तपस्विनी ताः तपस्विन्यः, सा देवी ताः देव्यः। अस्तु, शोभनम्। इदानीं चर्चां कुर्मः नपुंसकलिङ्गस्य। तत् पुस्तकं तानि पुस्तकानि, तत् पुस्तकं तानि पुस्तकानि, तत् तानि, कानि पुस्तकानि, तानि पुस्तकानि, तत् पुस्तकं तानि पुस्तकानि, एतत् तत् पुष्पम् एतानि पुष्पाणि, तत् पुष्पम् एतानि पुष्पाणि, कानि पुष्पाणि, तानि पुष्पाणि, तत् पुष्पं तानि पुष्पाणि, कानि पुष्पाणि, तानि पुष्पाणि। पश्यन्तु, एकवचनं तत्, बहुवचनं तानि। अस्तु, कः पठिष्यति? हस्तम् उन्नयन्तु। ये पठितवन्तः न, ये न पठितवन्तः इदानीं तेषाम् अन्वेषणम् अहं करोमि। कृपया हस्तम् उन्नयन्तु, शीघ्रं कः पठितुमिच्छति? लोकेश कुमार महोदय, लोकेश कुमार जोशी महोदय वदतु। जी, ते बालकाः। न न, ये पठतु। जी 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 जी। तत् पुष्पं तानि पुष्पाणि, तत् फलं तानि फलानि, तत् पर्णं तानि पर्णानि, तत् वाहनं तानि वाहनानि, तत् यन्त्रं तानि यन्त्राणि, तत् चक्रं तानि चक्राणि। शोभनम्, धन्यवाद। उत्तमं, शोभनम्, उत्तमं। तत् तानि, ते बालकाः, के बालकाः, ते बालकाः, एते वेद्याः, ते बालकाः, एते वेद्याः, ते एते, ते वृक्षाः, एते सैनिकाः, ते वृक्षाः, एते सैनिकाः, ते एते, एतत् सर्वं बहुवचनमस्ति। ताः शिक्षिकाः, काः शिक्षिकाः, ताः शिक्षिकाः, एताः बालिकाः, ताः शिक्षिकाः, एताः बालिकाः। पश्यन्तु, ताः गृहिण्यः, काः गृहिण्यः, ताः गृहिण्यः, एताः नर्तक्यः, ताः गृहिण्यः, एताः नर्तक्यः। अस्तु, तानि कंकणानि एतानि पुष्पाणि, तानि कंकणानि एतानि पुष्पाणि। पश्यन्तु, तानि कंकणानि एतानि पुष्पाणि। अस्तु, तानि, तानि फलानि, तानि फलानि, एतानि कानि वस्त्राणि, एतानि करवस्त्राणि। अस्तु, तत् एकवचनम्, एतस्य भवन्तः स्क्रीन्शाट् स्वीकुर्वन्तु। एतत् अमूल्यमस्ति, एकवचनं बहुवचनं। एषः एते, एषा एताः, एतत् एतानि। अस्तु, एकवचनं बहुवचनं। सः ते, एषः एते, सा ताः, एषा एताः, तत् तानि, एतत् एतानि। अस्तु, भवन्तः एतत् लिखन्तु, चेट् कॉपी मध्ये लिखन्तु। देखिए, वाला अब जो आगे होने वाला है वो सब इसी बेस पे होगा। एक वचन बहुवचन आपकी आना चाहिए। एक वचनम बहुवचनम। सः ते, एषः एते, सा ताः, एषा एताः, तत् तानि, एतत् एतानि। प्रश्न, एक वचनम बहुवचनम। कः के, है ना? प्रश्न प्रश्नवाचक होगा कः के, का कानि, किम कानि, का कः, किम कानि। अस्तु,
तर्हि कुसुम भगिनी समय अभवत् वा? कुसुम भगिनी समय अभवत् वा? सम्भवतः सः नास्ति अत्र। अस्तु, तावत् अग्रे चलामः। तानि एतानि फरक किम् अस्ति? फरक अर्थात अच्छा फरक किम् अस्ति? तानि अर्थात दूर, एतानि अर्थात समीप। ठीक है, तानि एतानि, तानि एतानि, तत् तानि एतत् एतानि। पश्यन्तु, यदि समीपम् अस्ति न तर्हि वयम् एतस्य योजनं कुर्वन्तु। ए इति योजनं कुर्वन्तु। यदि समीपम् अस्ति तर्हि, यदि दूरम् अस्ति तर्हि ए हटा दो, है ना? अस्तु, तर्हि किम् आगमिष्यति अत्र, कृपया वदन्तु। कृपया वदन्तु शीघ्रं सर्वे। किम् अस्ति एतत्? एताः दीपाः एषः दीपः। एतत् किम्? ताः दीपाः। एतत् किम्? अतः किम् अस्ति? एतत् ते दीपः दीपाः ते दीपाः एतानि ते दीपाः, ते दीपाः। दीपाः दण्ड दण्ड। एते दण्डः। एते दण्डाः एते दण्डः एते दण्डाः। एते एते दण्डायाः अस्तु, शुभम्। अग्रे चलामः। एते कः एतानि दण्डानि दण्डक दण्डे दण्डानि। चेतन महोदय, दंड पुल्लिंग अस्ति न? दण्डः दण्डाः। दण्डाः, दण्डानि नास्ति। दण्डः पुल्लिंग। दण्डः दण्डौ दण्डाः। एता दण्डाः मापिका मापिका मापिकायाः मापिकायाः। एताः मापिकाः। वयं केवलं बहुवचनं एते मापिका एताः मापिकाः। एताः मापिकाः एते मापिकाः मापिकाः। एताः एताः शाटिकाः ताः मापिकाः। एतानि ताः शाटिकाः। शाटिका शाटिकाः शाटिकाः। मापिका मापिकाः। शाटिका। शाटिकाः शाटिका शाटिकाः। अस्तु, एताः शाटिकाः लेखनी लेखन्यः। लेखन्यः कूपी लेखन्यः। कूप्यः लेखन्यः। अस्तु कूप्यः। एषः अस्तु, भवन्तः सम्यक् रूपेण अभ्यासं कुर्वन्तु। कुसुम भगिनी, अद्य कापि प्रस्तुतिः अस्ति वा गीतस्य? कुसुम भगिनी अस्ति वा गतवती? अस्ति, कुसुम भगिनी अस्ति। महोदय अद्य प्रस्तुति अस्ति वा? प्रस्तुति कस्यापि कापि प्रस्तुतिः अस्ति वा? प्रस्तुति यदि नास्ति तर्हि चिन्ता मास्तु। कल्याणमन्त्रं वदामः और प्रश्नोत्तर ले लेते हैं। प्रश्नं स्वीकुर्मः। कल्याणमन्त्रं वदामः, है ना? अच्छा, नीलम बजाज भगिनी अस्ति। नीलम भगिनी, आप मैंने को होस्ट बनाया, आपने पहले वो गीतमाला में भाग लिया था, आप वही है नीलम बजाज भगिनी? आम आम। आप अच्छा गाते हैं ना? नीलम भगिनी है तो एक छोटी सी प्रस्तुति लेनी है तो ले सकते हैं।
अच्छा, अरे वाह, शोभनम। नीलम भगिनी गायितुं शक्नोति वा? एकनिमिष। आम आम, छोटा सा गीत ले लेते हैं। नीलम भगिनी बहुत अच्छा गाते हैं, पहले भी उन्होंने गीतमाला में भाग लिया हुआ है हमारे साथ। छोटा सा गीत है। आम, हाँ। हिमशिला मंडितं भारतं योग विज्ञान विद्यारतं तं च वन्दामहे तं च सेवामहे तं नमामो वयम्। हिमशिला मंडितं भारतम्। हिमशिला मंडितं भारतम् योग विज्ञान विद्यारतं तं च वन्दामहे तं च सेवामहे तं नमामो वयम्। हिमशिला मंडितं भारतम्। अमृतं यस्य गंगाजलम् अमृतं यस्य काननफलम् अमृतं यस्य गंगाजलम् अमृतं यस्य काननफलम् अभी सम्यक धन्यवाद। सम्यक। कोई बात नहीं, एकदम अचानक बोला है। नीलम भगिनी को बहुत दिनों बाद देखा तो मैंने कहा एक बार उन्हीं से निवेदन करते हैं। धन्यवाद धन्यवाद। चेतन महोदय, अच्छा, कल्याण मंत्र कृते अहम क्या वदिष्यति? नूतन छात्रों में से कोई? नूतन में से अहम अर्चना जोशी भगिनी वदतु। आम भगिनी, अनम्यूट करो तो। बोलो भगिनी, बता दो। कल्याण मंत्र बोलिए। हाँ। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्ति शान्ति शान्ति। सर्वेभ्यः